వినాయకుని పుట్టినరోజును పురస్కరించుకొని మినిస్టర్ ఆనం రామనారాయణ రెడ్డి ఇంటి వద్ద పండగ వాతావరణం నెలకొంది. మినిస్టర్ ఆనం రామనారాయణ రెడ్డి గారు, అదేవిధంగా ఆయన కుమారుడు ఆనం శుభకర్ రెడ్డి గారు మినిస్టర్ ఆనం రామనారాయణ రెడ్డి గారు ఆయన కుమారుడు ఆనం శుభకర్ రెడ్డి గారు ఈ కార్యక్రమాన్ని జయప్రదం చేశారు. भयारोग्यैश्वर्याभिवृद्ध्यर्थमिष्टकाम्यार्दसिद्ध्यर्थं श्री वरसिद्धि विनायक स्वामी नम दिव्य परिपूर्ण अनुकूल अनुग्रहता कृपा कटाक्ष वीक्षण योग्यता सिद्धिरस्तु दिनदिन प्रवर्धमानाभिवृद्धिरस्तु। क्रमे पृथिव्या सप्तदामभिः ओं यदं विष्णुर्विचक्रमे त्रिधानि तदे पदं समूढमस्य वागं सुरे ओं त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः ततो धर्माणि धारयन्नो ओं विष्णोः कर्माणि पश्यदयतो व्रतानि भस्मसे इन्द्रस्य योज्य सखा ओं तद्विष्णो परमं पदकं सदा पश्यन्ति सूर्यः दिवे वचक्षुरादतं तद्विप्रासो विपण्यवो जाग्रवां सस्समिन्दते विष्णोर्यत्परमं पदं यज्ञस्य घोषस्य प्रत्युष्टकं रक्ष प्रत्युष्ट अरातयः प्रियमगाद्विषणा परिहरच्छमनना कृता स्वधया वितष्टत आवहन्ति कवयः पुरस्तात् देवेभ्यो जुष्टमिह परिहरासते देवानां परिशोतमसि पुरुषवृद्धमसि देवपरिहरमात्वान्वन्मातिरिक्पर्वतेराध्यासमाच्छेत्ता ते मारिषं देवपरिः शतबलिसंविरोह सहस्रबलिसा विवयगुं बृहेमा तन्नो दन्ति प्रचोदयात् श्रीवरसिद्धि विनायक स्वामिनमः विशेष वेदोक्तपूर्वक दिव्यमन्त्रोक्तपूर्वक सायंकालार्चनं सर्वं समर्पयामि। पूर्णं दधाति मदव्यो सानीति एकता ब्रह्मण उपहरति एकदैव यजमान आयुस्तेजो दधाति। ओम श्री वरसिद्धि विनायक स्वामी देवताभ्यो नमः दिव्यानंद कर्पूर नीराजनं दर्शयामि नमस्करोमि। ओम नमो नमो भवति जायमानोन्नामेत्यग्रे आनन्देभ्यो विदधात् जायेन्द्र चन्द्रमास्ति दीर्घमायुः। ओम यज्ञस्य घोषस्य प्रत्युष्टं रक्षप्रत्युष्टारादयः प्रेमगात् शतं जीव शरदा वर्धमानित्यभिनकमा भवति शतमिति शतं दीर्घमायुः मरुतयेन वर्धयन्ति शतमेनमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः। प्रवर्धमानाभिवृद्धिरस्तु सर्वाटङ्कदोष शत्रुबाध सर्वान् निवारणमस्तु सर्वकार्येषु विजये भवेत् सिद्धिरस्तु।